ओंकारोबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंगारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराण सप्तमस्कन्ध द्वितीयोऽध्यायः। हिरण्याक्ष वध हेबा परे हिरण्यकशिपुर निज माता तथा कुटुंब लोकों को आश्वासना। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुका। नारद उवाच भ्रातर्जीवं विनिहते हरिणा क्रोडमूर्तिना हिरण्यकशिपुराजन् पर्यतप्य दृशासु च। आह चेदं वृषाघूर्णः सन्दष्टदशनच्छद कोपज्वलद्भ्यां चक्षुर्भ्यां निरीक्ष्यन् धूम्रमम्बरम्। कराळदंष्ट्रग्रदृष्ट्या दृष्टिभ्य भ्रुकुटीमुख शूलम् उद्यम्य सदसि दानवानेत् अब्रवीत्। भो भो दानवदैत्येय द्विमूर्धन्यशम्बर शतबाहो हयग्रीव नमुचे पाकइल्लळ। विप्रचित्ते मम वचः कुलोमन् सकुनादय शृणुतानन्तरं सर्वे क्रियतामासुमाचिरम्। सपत्नैर्घातितः क्षुद्रैर्भ्राता मे दयितः सुहृत् प्राश्नैर्ग्राहेण हरिणा समेनाप्युपधानवैवनैः। तस्य त्यक्तस्वभावस्य भ्रूणैर्मायावनौकस भजन्तं भजमानस्य बालस्यैवास्थिरात्मनः। मत्शूलभिन्नग्रीवस्य भूरिणा रुधिरेण वै रुधिरप्रियं तर्पयिष्ये भ्रातरं मे गतव्यथ। तस्मिन् कुटे हिते नष्टे
कृत्तमूले वनस्पतौ विटवा इव शुष्यन्ति विष्णुप्राणादिवौकसः तावच्चात भुवं यूयं विप्रक्षत्र समेधितां सुदयध्वं तपोयज्ञ स्वाध्याय व्रतदानिन विष्णुद्वियक्रियामूलो यज्ञो धर्ममयः पुमान् देवर्षि पितृभूतानां धर्मस्य च परायणम् यत्र तत्र द्विजागावो वेदावर्णाश्रमः क्रिया तं तं जनपदं जात सन्दीपयत पृष्ठत इति ते भर्तृनिर्देशम् आदाय शिरसा धृता तथा प्रजानां कदनं विदधु कदनप्रिया पुरोग्रामो व्रजोद्यान क्षेत्ररामाश्रमाकरन् खेट खर्वटघोषांश्च ददहुः पत्तनानि च केचित् खनित्रैर्विभुज सेतुप्राकारगोपुरान् आजीव्यांसि सिदुर्वृक्षान् केचित् परशुपाणयः प्रादहन् शरणान्यन्ये प्रजानां जोडितोल्लुकैः एवं विप्रकृते लोके दैत्येन्द्रानुचरैर्मुहुः दिवं देवः परित्यज्य भुवि चेरुरलक्षितः हिरण्यकशिपुर्भ्रातु सम्परे तस्य दुःखितः कृत्वा कटोदकादीनि भ्रातृपुत्रान् सान्त्वयत् शकुनिं संवरं धृष्टं भूतसन्तापनं वृकं कालनाभं महानाभं हरिश्मश्रुमथोत्कचं तन्मातरं वृषाभानुं दितिं च जननीं गिरा सुरक्षया देशकालज्ञ इदमाह जनेश्वर हिरण्यकशिपुरुवाच अम्बाम्ब हे वधुः पुत्रा वीरम् आर्हत शोचितुं रिपोरभिमुखे श्लाघ्य शूराणां वदईप्सिता भूतानां यः संवासः प्रपायामिव सुव्रते दैवे नैकत्र नीतानाम् उन्नीतानां स्वकर्मभिः नित्य आत्माद्वयः शुद्धः सर्वगः सर्ववित्पर धत्ते सावात्मनो लिङ्गं मायया विसृजन् गुणान् यथां हसा प्रचलता तरोऽपि चला इव चक्षुषा भ्राम्यमाणेन दृश्यते चलति बहु एवं गुणैर्भ्राम्यमाणे मनस्य विकलः पुमान् जाति तत् साम्यतां भद्रे यलिङ्गो लिङ्गवानिव एष आत्मविपर्यासो यलिङ्गे लिङ्गभावना एष प्रिया प्रिययोगो वियोगो कर्मसंस्कृतिः सम्भवश्च विनाशश्च शोकश्च विविधश्रुत अविवेकश्च चिन्ता च विवेकश्रुतिरेव च अत्राप्युदाहरन्तम् इतिहासं पुरातनं जमस्य प्रेतबन्धूनां संवादं तं निबोधत उशिनरेष्वभूद्राजा सुजज्ञ इति विश्रुत सपत्नैर्निहतो युद्धे ज्ञातयस्तमुपासत विशीर्णरत्नकवचं बिभ्रष्टाभरणस्वजं शरनिर्भिन्नहृदयं शयानं श्रुगाविलं प्रकीर्णकेशं ध्वस्ताख्यं रभसादष्टदच्छदं रजः कुण्ठमुखाम्भोजं छिन्नायुधभुजं हृदे उशीनरेन्द्रविधिना तथा कृतं पतिं महिष प्रसमीक्ष्य दुःखिता हताः स्मनाथेति करैरुरभृशं घ्नन्त्यो मुहूर्तप्रदयोर्नृपापपापतन् रुदत्य उच्चैर्दयिताङ्घ्रिपङ्कजं सिञ्चन्त्य अश्रैः कुचकुङ्कुमारुणैः विस्रस्तकेशाभरणाः सुतं नृणां सृजन्त्य आक्रन्दनया विलेपिरे ओहो विधात्रा करुणेन नः प्रभो भवान् प्रणीतो जोगगोचरां दशाम् उशीनराणामसि वृत्तिदः पुरा ऋतोऽधुना येन सुतां विवर्धनम् त्वया कृतज्ञेन वयं महीपते कथं विनाश्यामो सुरत्नमेन ते तत्रानुजानं तव वीरपादयोः
शुश्रुतीनां दिश यत्र जास्यसि एवं विलपतीनां वै परिगृह्य मृतं पतिम् अनिच्छतीनां निर्हारम् अर्कस्तं सन्निवर्तत तत्र प्रेतबन्धूनाम् आश्रित्य परिदेवितम् आह तान् बालको भूत्वा जमः स्वयम् उपागतः जम उवाच अहोमीशां वयसाधिकानां विपश्यतां लोकविधिं विमोह यत्र गत तत्र गतं मनुष्यं स्वयं स्वधर्मा अपि शोचन्त पार्थम् ओहो वयं धन्यतमा तत्र त्यक्ताः पितृभ्यां न विचिन्तयामः अभक्ष्यमाणा अबलावृकादिभिः सरक्षिता रक्षति जो हि गर्भे ज इच्छये सश्रित्य दमव्ययो ज एव रक्षत बलुं पतेत च तस्या बलाः क्रीडनमाहुरुति शिचुश्चराचरं निग्रहसंग्रहे प्रभुः पथिच्युतं तिष्ठति दिष्टरक्षितं गृहे स्थितं तद्विहितं विनश्यति जीवत्युनाथोऽपि तदीक्षितो वने गृहेऽपि गुप्तस्य हतो न जीवति भूतानि तस्थैर्निर्जीयजौनिकर्मभिर्भवन्ति कालेन भवन्ति सर्वश न तत्र आत्मा प्रकृतावपि स्थितस्तस्य गुणैरन्यतमो निबध्यते इदं शरीरं पुरुषस्य मोहजं यथा पृथग्भिर्भौतिकं यते गृहं यथोदकैः पार्थिवतेजैर्सर्जनः कालेन जातो विकृतो विनश्यति यथा नूलो दारुषु भिन्नयते यथा नीलो देहगतो पृथक् स्थितः यथा नभः सर्वगतं न सज्जते तथा पुमान् सर्वगुणाश्रयः परः सुयोग्यो नन्वयं शेते मूढा जमनसो तथा जश्रोता जोऽनुभक्तेः स न दृश्येत कर्हिचित् न श्रोता नानुभक्तायं मुख्यप्यत्र महानसु जस्तुह्येन्द्रियवानात्मा स चान्यः प्राणदेहयो भूतेन्द्रियं मनोलिङ्गान् देहानुच्चावचान् विभु भजत्युत्सृजति ह्यन्नश्चापि स्वेन तेजसा यावत् लिङ्गान्वितो ह्यात्मा तावत् कर्म निबन्धनं ततो विपर्ययः क्लेशो मायायोगोऽनुवर्तते वितथाभिनिवेशोऽयं यद्गुणेष्वर्थदृग्वचः यथा मनोरथः स्वप्नः सर्वमिन्द्रियकं दृशा अथ नित्यम् अनित्यं वा नेह शोचन्ति तद्विदः नान्यथा शक्यते कर्तुं स्वभावः शोचतामिति लुब्धको विपिने कश्चित् पक्षिणां निर्मितोऽन्तकः वितत्य जालं विदधे तत्र प्रलोभयन् कुलिङ्गमिथुनं तत्र विचरत् समदृश्यत तयोः कुलिङ्गी सहसा लुब्धकेन प्रलोभिता सा सज्जत शितस्तन्त्यां महिषी कालजन्त्रिता कुलिङ्गस्तां यथापन्नां निरीक्ष्य वृषदुःखितः स्नेहादकल्पकृपणां पर्यदेवयत् अहो अकरुणो देव स्त्रिया अकरुणया विभु कृपणं मानसोऽत्यन्त्या दीनया किं करिष्यति कामं नयतु मां देव किमर्थेनात्मनो हि मे दीनेन जीविता दुःखम् अनेन विधुरायुषा कथं त्वजातपक्षांस्तान् मातृहीनान् विभर्म्यहं मन्दभाग्याः प्रतीक्षन्ते नीडे मे मातरं प्रजाः एवं कुलिङ्गं विलपन्तमारात् प्रियावियोगातुरमश्रुकण्ठं स एव तं शाकुनिकः शरणो विव्याधकालप्रहितो विलीनः एवं जूयं पश्यन्तम् आत्मापायमबुद्धयः नैनं प्राक्षस्यते स्वच्छञ्च पतिं वर्षशतैरपि हिरण्यकशिपुरुवाच बाल एवं प्रवदति सर्वे विस्मृतचेतस ज्ञातो यो मे निरे सर्वम् अनित्यमयोत्थितम् जम एतत् उपाख्याय तत्रैवान्तरधीयत ज्ञातो योऽपि सुजज्ञश्च चक्रुर्जत् साम्प्रदायिकम्
ततः शोचतमापूयं ततः शोचतमाजूयं परं चात्मन एव च को आत्मा कः परो वात्र स्वीयः पारक्य एव वा सोपाराभिनिवेशेन विना ज्ञानेन देहिनां नारद उवाच इति दैत्यपतेर्वाक्यं दितिराकर्ण्य सस्नुषा पुत्रशोकं क्षणात् त्यक्त्वा तत्त्वे चित्तमधारयत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे दितिशोकापनयनं नाम द्वितीयोऽध्यायः। भीमस्यापीर्णे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धं अशुद्धं वा मम दोषः न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।